इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य प्रायशः 13,000 कोटिरूप्यकाणां स्वास्थ्यक्षेत्रसम्बद्धानां बहुविध प्रकल्पानां परियोजनानां च उद्घाटनं शिलान्यासः च कृतः। देशस्य 40 स्थलेषु अद्य वृत्तिमेलकम् आयोजितम्। प्रधानमन्त्री अत्रावसरे नवनियुक्तेभ्यः युवभ्यः 51,000 यावत् नियुक्तिपत्राणि प्रदत्तवान्। जम्मूकश्मीर राज्ये अखनूर मण्डले आतंकवादिभिः जाते एकस्मिन् संघर्षे सुरक्षाबलैः 3 आतंकवादिनः व्यापादिताः। महाराष्ट्र राज्ये एकलचरणीय मतदानाय अपि च झारखण्ड राज्ये द्वितीयचरणाय विधानसभा निर्वाचनाय च नामांकन पूरण प्रक्रिया अद्य सम्पन्ना। अपि च केन्द्रीय गृहमन्त्री अमितशाहः अद्य नवदिल्ल्यां मेजर ध्यानचन्द क्रीडाङ्गणे रन फॉर यूनिटी इत्येतां धावनक्रीडां हरितध्वजं प्रदर्शितवान्। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य धन्वन्तरि जयन्त्याः नवमस्य आयुर्वेद दिवसस्य च अवसरे नवदिल्ल्यां प्रायशः 50,812 कोटिरूप्यकाणां स्वास्थ्यक्षेत्रसम्बद्धानां बहुविध प्रकल्पानां उद्घाटनं शिलान्यासः च कृतः। प्रधानमन्त्री आयुष्मान् भारत प्रधानमन्त्री जनारोग्य योजनायाः प्रमुख योजनायाः रूपेण 70 वर्षतः अधिकवयस्कानां सर्वेषां वरिष्ठ नागरिकाणां कृते स्वास्थ्य व्याप्ति विस्तारमपि प्रारब्धवान्। एतेन सर्वेषां वरिष्ठ नागरिकाणां आयस्य विचारं विना स्वास्थ्य रक्षणं प्रदातुं साहाय्यं मिलिष्यति। भारतस्य प्रथमस्य अखिल भारतीयायुर्वेद संस्थानस्य द्वितीयचरणस्य उद्घाटनम् अपि श्रीमोदी अकरोत्। अत्रावसरे प्रधानमन्त्री समुदीरितवान् यत् यदा देशस्य नागरिकाः स्वस्थाः भविष्यन्ति तदा देशस्य प्रगतिः द्रुतगत्या भवति। प्रशासनेन एतदर्थं स्वास्थ्यनीतेः 5 स्तम्भाः स्थापिताः। एते स्तम्भाः सन्ति निवारक स्वास्थ्यसेवाः, ससमयं निदानम्, अल्पमूल्येषु औषधयः, उपचाराः च ग्रामेषु नगरेषु च उचित स्वास्थ्य सेवा क्षेत्रे प्रौद्योगिकीनां विस्तारः इति। प्रधानमन्त्री पुनः निगदितवान् यत् देशाय प्रसन्नतायाः विषयो वर्तते यत् अयम् आयुर्वेद दिवसः 50,000 देशेषु समाचर्यते। प्रधानमन्त्री नरेन्द्रमोदी उक्तवान् यत् प्रशासनेन आत्मनिर्भर भारतस्य दिशि अनेकानि महत्वपूर्ण कार्याणि विहितानि। अन्तरिक्षं समेत्य विद्युद्वाहनं यावत् सर्वेषु प्रौद्योगिकीय सम्बद्धेषु क्षेत्रेषु मेक इन इण्डिया इति उपक्रमः अपि वर्धितः। श्रीमोदिना अग्रे प्रोक्तं यत् भारतं विश्वस्य तृतीया वर्धमाना अर्थव्यवस्था अपि अस्ति। भविष्यति प्रधानमन्त्री अद्य विभिन्नेषु प्राशासनिक विभागेषु संघटनेषु च 51,000 नवनियुक्तेभ्यः युवभ्यः नियुक्तिपत्राणि समर्पितवान्। अन्तर्जालीय माध्यमेन आयोजितं समारोहं सम्बोधयन् असौ प्रावोचत् यत् प्रशासनं युवभ्यः अधिकाधिकं वृत्त्यवसरान् प्रदातुं प्रतिबद्धं वर्तते। बीजेपी और एनडीए शासित राज्यों में भी लाखों युवाओं को नियुक्ति पत्र दिए गए हैं। हरियाणा में तो 26,000 युवाओं को नौकरी का उपहार मिला है। देश के युवाओं को ज्यादा से ज्यादा रोजगार मिले, ये हमारा कमिटमेंट है। श्रीमोदी पुनः अकथयत् प्रशासनं प्रधानमन्त्री इंटर्नशिप योजनायाः अन्तर्गतं देशस्य शीर्षेषु 500 समवायेषु युवभ्यः पेड इंटर्नशिप इति राशिपदात्री वृत्त्यवसरस्य प्रबन्धनानि कृतवान् इति। आज हर सेक्टर के उद्योगों को बढ़ावा मिल रहा है। इससे अलग अलग फील्ड के युवाओं के लिए नए मौके बन रहे हैं। आज देश में भारी निवेश हो रहा है और रिकॉर्ड अवसर बन रहे हैं। महाराष्ट्र राज्ये एकलचरणीय मतदानाय अपि च झारखण्ड राज्ये द्वितीयचरणाय विधानसभा निर्वाचनाय अद्य नामांकन पूरण प्रक्रिया सम्पन्ना। एतयोः द्वयोः राज्ययोः नामांकन पत्राणां निरीक्षणकार्यं श्वो भविष्यति।
प्रत्याशिनः नवम्बर मासस्य प्रथमदिनांकपर्यन्तं स्वीय नामांकन प्रत्यावर्तनं कर्तुं शक्यन्ते। महाराष्ट्रस्य 88,200 विधानसभा क्षेत्रेभ्यः तथा च झारखण्डस्य द्वितीयचरणस्य 38 विधानसभासनेभ्यः मतदानं अग्रिममासस्य 20 दिनांके भविष्यति। झारखण्ड महाराष्ट्र राज्ययोः विधानसभा निर्वाचनस्य मतगणना नवम्बर मासस्य 23 दिनांके भविष्यति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। विदेशमन्त्री डॉ एस जयशंकरः अद्य नवदिल्ल्यां सैन्याध्यक्षाणां सम्मेलनं सम्बोधितवान्। समारोहावधौ डॉ जयशंकरः वर्तमान भूराजनीतेः समस्याः, सम्भावनाः, उपलब्धीः च समाश्रित्य स्वकीयं वक्तव्यं प्रदत्तवान्। अत्रावसरे विदेशमन्त्री राष्ट्रिय सुरक्षां प्रभाविरीत्या स्थापयितुं प्रशासनस्य समग्रदृष्ट्याः आवश्यकता वर्तते इत्यपि उक्तवान्। केन्द्रीय गृहमन्त्री अमितशाहः अद्य नवदिल्ल्यां मेजर ध्यानचन्द क्रीडाङ्गणे रन फॉर यूनिटी इत्येतां धावनक्रीडां हरितध्वजं प्रदर्शितवान्। एषः कार्यक्रमः सरदार वल्लभभाई पटेल वर्यस्य जयन्त्यवसरे आयोजितः, यस्य जन्म अक्टूबर मासस्य 31 दिनांके 75,810 वर्षे अभवत्। अस्मिन् अवसरे गृहमन्त्रिणा प्रोक्तं यत् अद्य भारतं सर्वस्मिन् क्षेत्रे अग्रगामिनं भवितुं विश्वस्य समक्षे पदस्थरूपेण स्थितमस्ति तथा च अस्य कृते आधारशिला सरदार पटेलवर्येण स्थापिता आसीत्। सरदार वल्लभभाई पटेलस्य योगदानानां स्मरणं कृत्वा गृहमन्त्रिणा प्रोक्तं यत् तेन पटेलवर्येण संयुक्तभारतस्य स्थापनाय विभिन्न राजतन्त्रान् एकसूत्रेण संघटितं कर्तुं महत्वपूर्णं योगदानं प्रदत्तवान्। आजादी के बाद 553 से ज्यादा राजे रजवाड़ों को एकत्रित करने का एक बहुत बड़ी समस्या देश के सामने अचानक ही आकर पड़ी। सरदार साहब ही थे जिन्होंने दृढ़ इच्छा शक्ति से सबको एकत्रित कर आज के भारतीय संघ का मानचित्र हम सब ने लाया। आज देश एक होकर दुनिया के सामने मजबूती के साथ खड़ा है। जम्मू कश्मीर राज्ये जम्मू संभागस्य अखनूर मण्डले आतंकवादिभिः जाते एकस्मिन् संघर्षे सुरक्षाबलैः 3 आतंकवादिनः व्यापादिताः। आतंकवादिनः सेनासमूहस्य रुग्णवाहनस्योपरि आक्रमणं कृतवन्तः। सुरक्षाबलैः सञ्चालिते एकस्मिन् संयुक्ताभियाने 3 आतंकवादिनः एते मारिताः। संघर्षोऽयं सम्पन्नः, तत्रैव आतंकिनां शवान्वेषणकार्यं सम्प्रति विधीयते। प्रधानमन्त्री अद्य धनत्रयोदश्याः श्रीधनवन्तरी जयन्त्याः च शुभावसरे सकलेभ्यः नागरिकेभ्यः शुभकामनाः अयच्छत्। एकस्मिन् सामाजिक सन्देशपटले श्रीमोदी अलिखत् यत् भगवतः धन्वन्तर्याः आशीर्वादेन समेषां जीवनं सर्वदैव स्वास्थ्य, प्रसन्नता, समृद्धिभिः ओतप्रोतं स्यादिति। भगवतः श्रीरामस्य नगर्याम् अयोध्यायां दीपोत्सवः महदुत्साहेन आचरिष्यते। आशास्यते यत् अयं दीपोत्सवः भव्यं भविष्यति, यतोहि उत्तरप्रदेश प्रशासनेन सरयू नद्याः तटे 28 दीपान् प्रज्वाल्य नवीनं कीर्तिमानं निर्मास्यते। सम्पूर्णा नगरी दीपोत्सवाय उत्साहिता चास्ति। अपि च अस्मै आयोजनाय अयोध्यानगरी सर्वविधप्रकारेण सज्जतास्ति। अन्ते च मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य प्रायशः 13,000 कोटि रूप्यकाणां स्वास्थ्यक्षेत्रसम्बद्धानां बहुविध प्रकल्पानां परियोजनानाम् उद्घाटनं शिलान्यासः च कृतः। देशस्य 40 स्थलेषु अद्य वृत्तिमेलकम् आयोजितम्। प्रधानमन्त्री नवनियुक्तेभ्यः युवभ्यः 51,000 यावत् नियुक्तिपत्राणि प्रदत्तवान्। इति वार्ताः।